नमस्कारः। मम नाम श्रीविद्या। संस्कृतभारती IIT रूर्की मध्ये मौखिकपरीक्षार्थं द्वितीयः विषयः सुभाषितम् अत्र प्रेषितुम् इच्छामि। सुभाषितं साहित्यसङ्गीतकला विहीनः साक्षात् पशुः पुच्छविषाणहीनः तृणं न खादन् अपि जीवमानः तद्भागधेयं परमं पशूनां। पदच्छेदः साहित्य संगीत कला विहीनः साक्षात् पशुः पुच्छविषाणहीनः तृणं न खादन् अपि जीवमानः तद् भागधेयं परमं पशूनां। सन्धिः खादन्नपि पूर्वपदं खादन् उत्तरपदम् अपि पूर्वपदं खादन् उत्तरपदम् अपि मिलित्वा खादन्नपि अस्ति। न्यमुदागमसन्धिः अस्ति। खादन् पदे अन्तिम अक्षरः नकारः अस्ति। नकारः पूर्व अक्षरः दकारः अस्ति। दकारः गुणिताक्षरम् अत्र दकारः अन्तिम अक्षर अकारः इत्युक्ते स्वरः। अपि पदस्य प्रथमः अक्षरः अकारः अस्ति। न्यमुदागमसन्धिः अत्र अस्ति। भावार्थः किञ्चित् मनुष्याः सांस्कृतिकसाहित्यविषये ज्ञातुं समयः न ददाति। सङ्गीतसाहित्यकला विषये ज्ञातुं प्रयत्नं न करोति। ताः मनुष्याः पशुः एव भवन्ति। सुभाषितकारः वदति ताः तृणं न खादति किन्तु पशूनाम् अधिकं भागधेयम् इति। धन्यवादः।